ॐ नागाधीश्वरविष्टरां फणिफणोत्तं सोरुरत्नावली भास्वद्देहलतां दिवाकरनिभान् नेत्रत्रयोद्भासितां मालाकुम्भकपालनीरजकरां चन्द्रार्धचूडां परां सर्वज्ञेश्वरभैरवाङ्कनिलयां पद्मावतीं चिन्तये। ॐ ऋषिरुवाच इत्याकन्यवचो देव्याः सदूतो मर्षपूरितः समाचस्तसमागम्य दैत्यराजाय विस्तरात् तस्य दूतस्य तद्वाक्यमाकर्ण्यासुरराट्ततः सक्रोधपाह दैत्यानामधिपं धूम्रलोचनं हे धूम्रलोचनाशत्वं स्वसैन्यपरिवारितः तामालय बलात् कृष्णां केशां कर्षणविह्वलाम् तत्परिद्राणतः कच्चिद्यदि वो तिष्ठते परः सहन्तव्यो मरोपापि यक्षो गन्धर्व एव वा। ऋषिरुवाच तेनाज्ञप्तस्ततः शीघ्रं सदैत्यो धूम्रलोचनः उतः षष्ट्या सहस्राणामसुराणां द्रुतं ययो सदुष्ट्वा तां ततो देवीं तुहिनाचलसंस्थितां जगादोच्चैः प्रयाहीति मूलं शुम्भनिशुम्भयोः न चेत् प्रीत्याद्य भवति मद्भक्तारमुपैष्यते ततो बलान्नयाम्येष केशाकर्षणविह्वलां। देव्युवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृतः बलान्नयसि मामेवं ततः किं ते करोम्यहं। ऋषिरुवाच इत्युक्तस्वभ्यधावत्तामसुरो धूम्रलोचनः हुंकारेणैव तं भस्म साच्चकाराम्बिका ततः अध क्रुद्धं महासैन्यमसुराणां तथाम्बिका ववर्षसायकैस्तीक्ष्णैस्तथा शक्तिपरिष्वधैः ततो धुतसर्कोपात् कृत्वा नादं सुभैरवं पपातासुरसेनायां सिंहो देव्याः स्ववाहनः कांसित्करप्रहारेण दैत्यानास्येन चापरान् आक्रम्य चाधरेणान्यान् सजघान महासुरान् केषां चित्पाटयामास नखैः कोष्ठानि केसरे तथा तलप्रहारेण शिरांसि कृतवान् पृथक् विच्छिन्न बाहुशिरसः कृतास्तेन तथा परे पपोचरुधिरं कोष्ठादन्येषां धृतकेसरः क्षणेन तद्बलं सर्वं क्षयन्नीतं महात्मना तेन केसरिणा देव्या वाहनेनातिकोपिन श्रुत्वा तमसुरं देव्या निहतं धूम्रलोचनं बलं चक्षयतं कृत्स्नं देवी केसरिणा तथा चकोपदैत्याधिपतिः प्रस्फुटितातः आज्ञापयामास ततो चण्डमुण्डो महासुरो शुकोपदैत्याधिपतिः प्रस्फुटितातः आज्ञापयामास ततो चण्डमुण्डो महासुरो हे चण्ड हे परिवारितो संशयो युधे तदा शेषायुधैः सर्वैरसुरैर्विनिहन्यतां तस्यां हतायां दुष्टायां सिंहे च विनिपातिते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा ताम्बिकाम्। सन्तु यजमानस्य कामाः नमो देव्यै महादेव्यै शिवायै सततं नमः। सांगाये सायुधाये सपरिवाराये सर्वात्मिकाये शताक्षै धूम्राक्षै नमः। ॐ नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै नियताः प्रकाशतां सांगाये सायुधाये सपरिवाराये सर्वात्मिकाये शताक्षै धूम्राक्षै आहुतिं समर्पयामि स्वाहा। शताक्षै धूम्राक्षै इदं नमः।